गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च परसुधारकायते परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणी शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां गणेशाय नमो नमः तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपतेनाधा सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वां गजवक्त्रश्च किं गजानन वेदादयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्रदयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजानं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पटते सुंवते चैव ब्रह्मभूतप्रदायकम् श्रीगणेशाय नमः देवापोचुः गजाननाय पूर्णाय सांख्यरूपमयायते, विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च परसुधारकायते, परशुधारकाय ते मूषकवाहनायैव वा। विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः तुभ्यम् शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपतेनाधा सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वां गजवक्त्रश्च किं गजानन वेदादयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्रदयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजानं शिवादयः ततानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजाननमुवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् श्रीगणेशाय नमः देवापूचुः गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्बा परसुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणी शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः तुभ्यं शिवस्य कुलदैवता विष्ण्वादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपतेनाधा सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वां गजवक्त्रश्च किं स्तुमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्रदयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वम् स्फूर्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्त्वम् गजाननम् शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजाननमुवाच भवत्कृतमिदं स्तोत्रम् मदीयम् सर्वदम् भवेत् पठते सुते चैव ब्रह्मभूतप्रदायकम् श्रीगणेशाय नमः देवापूचुः गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्बा परसुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणी शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपतेनाधा सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वां गजवक्त्रश्च किंस्तुमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्रदयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वम् भूया तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननम् शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजाननमुवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वे चैव ब्रह्मभूतप्रदायकम् श्रीगणेशाय नमः देवापूचुः गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकायते, ते सर्वेषां देहाय गणेशाय नमो नमः तुभ्यं शिवस्य कुलदैवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपतेनाधा सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च माया आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति कदाकारा भवन्ति ते तेन त्वां गजवक्त्रश्च किं स्तुमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्रदयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं भूर्या तद्दर्शनात्मना ेवमुक्त्वा प्रणेमुस्तं गजानं शिवादयः सदानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजाननमुवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते सुंवते चैव ब्रह्मभूतप्रदायकम् श्रीगणेशाय नमः देवावोचुः गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरं वा परसुधारकाय ते मूषकवाहनायैव विश्वय नमो नमः अनन्तविभवायैव परेषां पररूपिणी शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः तुभ्यं शिवस्य कुलदैवता विष्वादीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यम् ब्रह्मभूतप्रदायते सिद्धिबुद्धिपतेनाधा सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यम् सर्वोदरगताय च अमायिने च माया आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वां गजवक्त्रश्च किं स्तुमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्यश्च देवपाः शुक्रदयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तम् गजाननं शिवादयः तथानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् इति मौग्गलोक्तम् गजाननस्तोत्रं सम्पूर्णम्